यशाय च विष्टाय च नमो मेढ्यष्टमाय च सुमते च नमो हरस्राय च वामनाय च नमो सहते च हरिणीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्रयाय च प्रथमाय च नमः आशवेदाजलाय च नमः शीघ्राय च शीघ्राय च नमः ऊर्जाय च शून्याय च नमः स्वादस्याय च दीप्याय च नमो ज्येष्ठाय च निष्ठाय च नमः पूर्वजाय च रजाय च नमो मध्यमाय च गन्धाय च नमो यज्ञाय च बुद्ध्याय च नमः